కొన్ని రోజు జూమ్ करो दिल्ली चलना है अंकल हाँ आपकी जानी है हाँ ट्राउ जो तुम నాకు కొట్టేసి తప్పొచ్చు Pada
గుండెలోన దేవికి కులబీలమాల సర్వాంతర్యామికి సంపెంగళమాల మమతల మాతల్లికి మాలతి మాల ప్రేమైక్యమూర్తికి వందమాల దేవికి దే పూజ పాద పూజ నాదస్వరూపిణికి నాగమల్లిమాల మందస్మితవదనకు మందారమాల నాదస్వరూపిణికి నాగమల్లిమాల మందస్మితవదనకు మందారమాల తీయని పలుకుల తల్లికి తులసి గణమాల మనసిరిగిన తల్లికి మరువపు మాల దేవికి దే పూజ పాదపు పూజ మంచి మనసుతో చేసే మల్లెల పూజ దేవికి దే పూజ పాద పూజ చల్లని చూపుల తల్లికి చంపకమాల కరుణాల బాలకి కమల పూలమాల చల్లని చూపుల తల్లికి చంపకమాల కరుణాల బాలకి కమల పూలమాల కలిదోషహారిణికి కలుక పూలమాల సుగుణాల రాశికి సన్నజాజిమాల దేవికి దే పూజ పాద పూజ మంచి మనసుతో చేసే మల్లెల పూజ దేవికి దే పూజ పాద పూజ పాద పూజ పాద పూజ దర్పణం దర్శయామి ఆరోహయామి స్నానారోహయామి గజానారోహయామి గణమోదక శ్యామల కర్ణ విలంబిత పుత్ర వామన రూప మహేశ్వర పుత్ర వీర వినాయక పాద నమస్తే మూర్తిక వాహన మోదక శ్యామల కర్ణ విలంబిత పుత్ర వామన రూప మహేశ్వర పుత్ర వీర వినాయక పాద నమస్తే వీర వినాయక పాద నమస్తే సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభ
దన్న తజ్జను జన్ను తద్దిని దిన్ను తద్ది తగదిన తొమ్ము తద్దన్న దన్న తజ్జను జన్ను తద్దిని దిన్ను తద్ది తగదిన తొమ్ము తద్దన్న దన్న తద్ది తగదిన తొమ్ము తజ్జను జన్ను తద్ది తగదిన తొమ్ము తద్ది తగదిన తొమ్ము తగదినతం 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 జం జం తగ దిగ్ దిగ్ దిగ దిం దిం దిం
tadip dip taka tajam jam taka tadip dip taka dim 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 dinnagar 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 taka dim dip dinnagar taka dim dip dinnagar taka dim dip dinnagar taka dim
వస్తుందిలే వెళ్ళి ఫోటోలు తీయకూడదు బాబు. దీపం కావాలండి ఎవరికైనా
చాలా పని మమ్మల్ని కొలువు పైనుంచి 2 లైన్ ఆ పైన వెలిగిస్తాడు లైన్ వదిలేసి వంగుతావు నా చేపించుకోక మనం प्राणायामे विनियोगः ओम भुवः ओम स्वः ओम
जगन्मोहन रेड्डी नाम देस्य धर्मपत्न्याः भारतीय केन्द्रस्य सह कुटुम्बानां परिवारस्य यजमानस्य धनव्यवस्थास्य श्रीनिवासरावस्य धर्मपत्न्याः श्रीवाणी नाम देस्याः यजमानस्य राष्ट्रसूत्र परिपालन अधिकारिद्वारा मल्लेश्वर स्वामीका परिपूर्ण अनुग्रहगणाद्वारा प्रजारंजक परिपालन अधिकारी श्री कांग्रेस मल्लेश्वर इंद्रगिराद्रि महापर्वते काले गंगा पार्वती समेत मल्लेश्वर स्वामी राष्ट्रदीपालन कला देव आख्यन कर्म करिष्ये आदो निर्विघ्नेन महागणेश देवता प्रार्थना करिष्ये श्रीमन् महागणाधिपते नमो नमः शांतये कवचाराधन करिष्ये अवश्यं गन्धपुष्प अष्टैरक्षः ओम प्रदत्संख्ये विष्णु खड्गे रुद्रमाश्रिताः मूले तत्र स्थितो मध्ये मातृगणाः सप्तद्वीपा वसुन्धरा अङ्गैश्चरिता सर्वे कलशकुम्भसमाश्रिताः आगवसे शुद्धावति पवित्रे परिष्ठते स्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वाभूतान्यपः पशव आपो नमापो नमापो सम्राडापो विराडापो ज्योतिविश्याभो विजुविश्यापरिमापो सर्वा देवता आपो भूर्भुवश्वदापको गङ्गे च कृष्णे गोदावरी सरस्वती नर्मदे कावेरी जले कावेरी तुङ्गभद्राजा कृष्णगङ्गा पंचगङ्गा प्रतीताः अयं दुर्गा श्रीकारकाः कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवं देवीम् आत्मानं च सम्प्रोक्ष्य ध्यानम् ओं श्री दुर्गा मल्लेश्वर देवताभ्यो नमो नमः ओं नमः शिवाभ्यां नवयौवनाभ्यां सहस्राभ्यां प्रबुद्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां श्री परमेश्वर देवताभ्यो नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे श्रीकाराय नमो नमः महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे अकालाय नमो नमः वाहनं वृषभोगिस्य वासुकिकण्ठभूषणं वालेहित्यधरं वन्दे वकाराय नमो नमः यत्र देवं सर्वव्यापिनमीश्वरं दिल्लिङ्गं पूजये नित्यं यकाराय नमो नमः ओं चित्रभुजे इन्दकलावतं से विशोणजे इन्दुरासोने इन्द्रेषु पाद्यान्वस उत्तमानहस्ते नमस्ते नमस्ते जगदेकमातः मातर्मे मधुकैटभिक्षत्राणापहारस्मिनि हे रामधूम्रलोचने हेतिन्दमुदादिनि विशेषे कृतोत्तरीयन्त्येन शुभावहे शुम्भर्धं ते संहाराजरञ्जं दिव्ये नमस्ते अम्बिके ध्यायामि आवाहयामि सर्वत्रैर्यं पुष्पं समर्पयामि पादं समर्पयामि ओम नमो सुनन्दाय सहस्रमूर्तये सहस्रपादाय शिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि पुरुषाय नमः पादयोः पाद्यं समर्पयामि
श्रीदुर्गामल्लेश्वरदेवताभ्यो नमो नमः हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो ब्रह्मणे नमो अस्वग्नये नमो पृथिव्यै नमो ओषधीभ्यः नमो वाच्ये नमो वाचस्पतये नमो विष्णवे भवते करोमि ॐ शान्तिः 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 तच्छ्रीरामणे रामयज्ञाय रामयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः अस्तु द्विपदे पिञ्जरिष्पदे ॐ शान्तिः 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 सहनावतु सहनौ भुनक्तु सहवीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्तिः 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 गङ्गापार्वतीश्वरदुर्गामल्लेश्वराभ्यो नमो नमः शुद्धोदकस्नानं समर्पयामि आचमनीयं समर्पयामि वस्त्रैक्मार्थं पुष्पं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्सहजं पुरस्तादो आयुष्यमन्त्रिणं शुद्धं यज्ञोपवीतं परमश्चतुर्यः यज्ञोपवीतार्थं समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये देवी नारायणि नमोस्तुते श्रीमल्लेश्वरदेवताभ्यो नमः यज्ञपुत्रार्थं पुष्पं समर्पयामि गन्धद्वारान्तरान्तर्शान्तिवशाङ्गरेखणीः ईश्वरेकं सर्वभूतानां दामिरभक्वये श्रियं दिव्यश्रीमण्डलं श्रीचन्दनं समर्पयामि आयनेते परायणे दूर्वाहारवत्पुष्पणीः मदास्यमण्डलीः कान्तमुदरसुराभिः अलङ्करणार्थं पुष्पं समर्पयामि माल्यार्थं कुङ्कुमविलेपने पुष्पैः पूजयामि ॐ नमः शिवाय शिवाय महावं महेशाय महावं भवेन्मनाय महावं त्रिपुराय महावं वामदेवाय महावं दुर्गाय महावं भद्रये महावं निर्भवेताय महावं खट्वाङ्गिने महावं श्रीष्ठाय महावं श्रीकण्ठाय महावं भक्तवत्सलाय महावं सर्वाय महावं त्रिलोकेशाय महावं श्रीकण्ठाय महावं शिवप्रियाय महावं उत्तराय महावं कपालिने महावं कामार्ये महावं अंधकासुरसूदनाय महावं गंगाधराय महावं ललाटाक्षाय महावं कालकालाय महावं प्रपालने महावं भीमाय महावं परस्वहस्ताय महावं भोगपाणये महावं जगाधराय महावं कैलासवासिने महावं कवचने महावं कठोराय महावं दुर्गान्तकाय महावं पुरुषान्तकाय महावं वृषभारूढाय महावं भस्मोद्घोषविग्रहाय महावं समप्रियाय महावं तरीमूर्ते महावं अनीश्वराय महावं समसूर्याग्निलोचनाय महावं हविष्ये महावं विज्ञमयाय महावं विज्ञानिने महावं भूषन्ते महावं रक्षाधरहराय महावं भवन्नेत्रे महावं अव्यक्ताय महावं सहस्राक्षाय महावं परमपदे महावं वर्गप्रदाय महावं अनन्ताय महावं तारकाय महावं परमेश्वराय महावं श्रीगङ्गापरस्मिताय महावं श्रीगङ्गाय महावं महावं वरदाभयत्राब्जाय महावं रेवादिर्विनाशिन्ये महावं प्रणत्य विशेषज्ञाय महावं यन्त्राकृति विराजिताय महावं भद्रपादप्रियाय महावं गोविन्द फलगामिन्ये महावं देवर्षिगणसन्तुष्टाय महावं वनमाला विभूषिताय महावं चन्द्रमस्तं संस्थाय महावं योगीमुद्रिताय महावं मत्तमातङ्गकरुणाय महावं हिरण्यवासनाय महावं धीये महावं जनाधारनरताय महावं योगिन्ये महावं योगधारण्ये महावं नटनाट्यैकनरताय महावं प्रणवाद्य घोराचारक्रियः यादवेन्द्र क्रोद्भूताय महावं त्रियवदगामिन्ये महावं सूर्यमण्डलमध्यस्थाय महावं चन्द्रमण्डलमध्यस्थाय महावं व्योममण्डलमध्यस्थाय महावं चक्रण्ये महावं चक्ररूपिण्ये महावं कालचक्रयुक्तस्थाय महावं चन्द्रमण्डल दर्पणाय महावं ज्योत्स्नालतालिप्ताङ्गे महावं महामारुत महावं सर्वमन्त्राश्रयाय महावं धीनवे महावं पापज्ञे महावं परमेश्वर्ये महावं चैतन्यार्घसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा दुष्टा द्रोणादित्यपाटला दक्षिणाराध्या दरस्मेतमुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती संस्थितवैभवा मनश्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमगेशी विमानस्थ
हस्तावज्रणै वामकेश्वरी पंचेज्ञप्रिया पंचप्रेतपंचाधिसायिनी पंचमी पंचभूतेसी पंचसंख्योपचारिणी शाश्वती शाश्वतेश्वर्या सर्मदा शंभुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधुकुष्मप्रेख्या बाला लीला विनोदिनी सुमंगली सुखकरी श्वेषाढ्या सुवासिनी सुवासिन्यश्च न प्रीता शोभना शुद्धमानसा बिंदुदर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखंडे सीतगुणांबा त्रिकोणक अनगाद्भुतचारित्रा वांछितार्थप्रदायिनी अभ्यासाजितयज्ञा च षडद्वादीतरूपिणी अव्याजकरुणामूर्तिरज्ञानद्वान्तदीपिका आबालगोपविता सर्वानुल्लङ्घ्य शासन श्रीचक्रराजनलया श्रीमत्त्रिपुरसुन्दरी श्री शिवा शिवशक्यैक्यरूपिणी ललिताम्बिकायै नमो नमः। ओं त्रिशक्तिस्वरूपकनकदुर्गाम्बिका पुरुष गंगा पार्वती समेत दुर्गा मल्लेश्वर स्वामी देवताभ्यो नमो नमः। नानाविध परिमल पत्र पुष्प अक्षतानि समर्पयामि इति धूपम् आघ्रापयामि। ओं वनस्पत्युर्भवेर्दिव्यै नानागन्धैः सुसंयुतः आर्घे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् इति धूपम् आघ्रापयामि। साध्यमेकाति संयुक्तं वह्निना योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यं तिमिरापः भर्च्यादीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोर दिव्यज्योतिर्नमोऽस्तु ते इति सहस्रदीपान् दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। अमृतनैवेद्यं समर्पयामि। ओं भूर्भुवस्सुवः। गंगा पार्वती समेत दुर्गा मल्लेश्वर स्वामी देवता प्रीत्यर्थं यथा भागं शकलीकृत नारिकेलपूर्वक अमृत कदलीफलानिवेदनं समर्पयामि। मध्ये मध्ये पानीयं समर्पयामि। उत्तरावतं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि। पूगीफलैश्च कर्पूरै नागवल्ली दलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् इति ताम्बूलं समर्पयामि। ताम्बूलचरणानन्तरं शुद्ध आचमनीयं समर्पयामि। दिव्यमङ्गलनीराजं दर्शयामि। ओं हिरण्यपात्रं मधो पूर्णं दधाति मधव्यसानीति एकधा ब्रह्मण उपहरति एकधैव यजमान आयुस्तेजो दधाति साम्राज्यं भोज्यं स्वाराध्यं वैराध्यं परमेष्टिगो राज्यं महाराध्यमाधिपत्यम्। ओं सम्राजञ्च विराजञ्च अभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रश्रिया मुखे दयामासकं श्रियामसे सन्तश्रीरस्तु। ओं अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। दिव्यमङ्गलनीराजं सन्दर्शयामि। नीराजसन्दर्शनानन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्करोमि। नमः पार्वतीपतये हर हर महादेव। अथ मंत्रपुष्पं सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। दिव्यपादारविन्दयोः वेदोक्त सुवर्ण दिव्य मंत्रपुष्पाञ्जलिं समर्पयामि। आत्मप्रेक्ष्य नमस्कारं। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापशम्भवः। त्राहि मां कृपया देवा शरणागतवत्सर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। आत्मरक्ष नमस्कारान् समर्पयामि। पुनः पूजां च करिष्ये। छत्रम् आच्छादयामि। चामराभ्यां वीजयामि। नृत्यं दर्शयामि।
गीतं श्रावयामि अश्वानारोहयामि वृषभानारोहयामि सिंहानारोहयामि व्याघ्रानारोहयामि समस्त राजोपचार देवोपचार शक्त्योपचार मंत्रोपचार भक्त्योपचार शास्त्रोपचार पूजानि समर्पयामि यस्याचनामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णां याति सद्यो वन्दे समच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देवा परिपूर्णं तथस्तु ते अनया ध्यान आवाहन प्रदोषकाल सहस्र दीपालंकर सेवाख्ये कर्मणि आचरित सर्वविध अर्चनेन एतत्फलं गंगा पार्वती समेत मल्लेश्वर स्वामी देवता दिव्य चरणारविन्दार्पितमस्तु परमेश्वरार्पणमस्तु तत्सद्ब्रह्मार्पणमस्तु लोककल्याण सिद्धिरस्तु अनेन आचरित सहस्र दीपालंकर सेवाख्ये कर्मणि तदंग वेदपारायणं करिष्ये। श्रीगुरुभ्यो नमः। हरिः ओं। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादानम् ॐ कद्रुद्राय प्रचेतसे मीळुष्टामायतव्यासे वोचेमशन्दामं हृदे अथा नो अदितिः करत्पश्वेन्द्रुभ्यो यथा गवे यथा तोकाय रुद्रियं यथा नो मित्रो वरुणो यथा रुद्रश्चिकेदति यथा विश्वे सजोषासः गाथपातिं मेधपातिं रुद्रञ्जलाशभेषजं तच्छंयोः सुम्नमीमहे यः शुक्र इव सूर्यो हिरण्यमिव रोचाते श्रेष्ठो देवानां वसुः शन्नः करत्यर्वाते सुगं मेषायामेष्ये नृभ्यो नारिभ्यो गवे अस्मे सोमश्रियमधिनिधेहि शतस्या नृणां महिश्रवस्तु विनृम्णं मानः सोमपरिबाधो मारातयो जुहुरन्तान् आना इन्दो वाजे भजा यास्ते प्रजा अमृतस्य परस्मिन् धामन् रतस्य मूर्धानाभा सोमवेन आभूषन्ति सोमवेदः इमा रुद्राय तपसे एकपर्दिने क्षयद्वीराय प्रभारामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नानातुरं मृळानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमासा विधेमते यच्छञ्चयोश्च मनोराये जे पिता तदश्यामतवा रुद्रप्रणीजुषु अश्यामा ते सुमतिन्देव यज्ञया क्षयद्वीरस्य तवा रुद्रमीढ्वः सुम्नायन्निद्विषो अस्माकमाचरारिष्टवीराजुहवामते हविः त्वेषं वयं रुद्रं यज्ञसाधं वङ्कुं कविमवासे निह्वायामहे आरे अस्मद्दैव्यं हेळो अस्य तु सुमतिमिद्वयमस्यावृणीमहे दिवो वा राहमारुषङ्गापर्दिनं द्वेषं रोपन्नमासा निह्वायामहे हस्ते बिभ्रद्भेषजा वार्याणि शर्मवर्मच्छर्दिरस्मभ्यं सत् इदं पित्रे मरुतामुच्यते वचस्वादो स्वादीयो रुद्राय वर्धानं रास्वाचनो अमृतमर्तभोजानं मने तोकायतनायाय मृळा मानो महान्तामुतमानो अर्भकं मान उक्षन्तमुतमाना उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिषः मानस्तोकेतना ये माना आयौ मानो गोषु मानो अश्वेषुरीरिषः वीरान् मानो रुद्रभामितो वाधीर्हविष्मन्दः सतमित्वा हवामहे उपाते स्तोमान् पशुपा इवाकारं रास्वा पितर्मरुतां सुम्नमस्मे भद्राहिते सुमतिर्मृळयत्तमाथा वयमव इत्ते वृणीमहे आरेते गोघ्नमुतपूरुषघ्नं क्षयद्वीरसुम्नमस्मे ते अस्तु मृळा च नो अधि च ब्रूहि देवाधा च नः शर्मा यच्छद्विपर्हा अवोचा मनमो अस्मा अवस्य वशृणोतु नो हवं रुद्रो मरुत्वान् तन्नो मित्रो वरुणो मामहन्तामदीति सिन्धुः पृथिवी उत द्यौः
लोककल्याणार्थं नित्योत्सवाङ्गभूत श्रीगंगा पार्वती मल्लेश्वर स्वामिनः परिपूर्णोद्याकटाक्षित्य मल्लेश्वर स्वामिनः प्रीत्यर्थं मान्दोदका सेवाङ्गत्वेन त्र्यम्बकमन्त्र सम्पूर्णित सिद्ध्योदविधानेन ध्यानावाहनं रहस्य मुखे विष्णु कंठे समानतः मूले तत्र दर्शनं नाम मुखे मात्र गणास्वरः विश्वदाकाशर्वे तत्र सिंहासनधारत्वे दोमे रगे स्वामी दर्शनवाणः अंगै शिरजास्त्रमे कलसाम समानतः कलसे तथा पृथ्वी देवजते मुखे देज्ञेत वसदे भोवा